इयम आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रथमं मुख्याः वार्ताः। राष्ट्रपतिना रामनाथ कोविंदेन अद्य गोवायां डोना पौला क्षेत्रे नूतन राजभवनस्य आधारशिला स्थापिता। निर्वाचन आयोगेन देशस्य षोडशाय राष्ट्रपति निर्वाचनाय अधिसूचना प्रवर्तिता। पंच प्रविधि परंपरा 5G स्पेक्ट्रम इत्यस्य सघोष विक्रयः 26वें दिनांके जुलाई मासस्य। भारतं श्वः आरभ्य आसियान देशानां विदेश मंत्रिणां प्रवर्तमानस्य विशिष्ट उपवेशनस्य आतिथ्यं विधास्यति। अपि च जलशक्ति मंत्रालयः श्वः नवदिल्ल्यां जलावरण सुरक्षा अधिनियम 21/2000 राष्ट्रीय कार्यशालां आयोजयिष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम इदानीं अपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानतापि। इदानीं वार्ताः विस्तरेण। राष्ट्रपतिः रामनाथ कोविन्दः अद्य गोवायाः राजधान्याः पणजी इत्यस्य समीपस्थे डोना पौला क्षेत्रे नूतन राजभवनस्य आधारशिलां संस्थापितवान्। नूतन भवनस्य निर्माणे वर्षा जल संचयन आदिभिः विविधोपायैः जलवायु परिवर्तनस्य प्रभावे न्यूनताम् आनेतुं प्रयासः करिष्यते। अस्मिन् अवसरे राज्यपालः श्रीधरन पिल्लई, मुख्यमंत्री प्रमोद सावन्तः, केन्द्रीय पर्यटन राज्यमंत्री श्रीपद नाइकः च इत्यादीन् समेत्य विविधा गणमान्याः सदस्याः उपस्थिताः आसन्। राज्यपालः मुख्यमंत्री च नूतन भवनस्य निर्माणाय राष्ट्रपतेः इच्छाशक्तिम् उद्दिश्य तस्मै आभारं प्रकटितवन्तौ। निर्वाचन आयोगेन देशस्य षोडशाय राष्ट्रपति निर्वाचनाय अधिसूचना प्रवर्तिता। अधिसूचनस्य अनुसारेण जून मासस्य 29 दिनांकं यावत् नामांकनाय आवेदनानि स्वीकरिष्यन्ते। राष्ट्रपति निर्वाचनाय मतदानं जुलाई मासस्य 18 दिनांके अथ च 21 दिनांके मतगणना भविष्यति। अवधेयं यत् वर्तमानस्य राष्ट्रपतेः रामनाथ कोविन्दस्य कार्यकालः जुलाई मासस्य 24 दिनांके समाप्तो भविष्यति। राष्ट्रपति निर्वाचने संविधानं अनुसृत्य आनुपातिक प्रणाल्या गुप्तं मतदानं भवति, यस्यान्तर्गतं राष्ट्रपति निर्वाचनं एकेन निर्वाचक मण्डलेन क्रियते, यस्मिन् लोकसभायाः राज्यसभायाः राज्य विधानसभानां च निर्वाचिताः सदस्याः भवन्ति। एतेषु दिल्ली पुदुच्चेरी विधानसभयोः निर्वाचिताः सदस्याः अपि सम्मिलिताः सन्ति। मतदानं संसदि विधानसभा परिसरेषु च भविष्यति। राष्ट्रपति निर्वाचने मतदातृणां संख्या 90-84,000 परिमिता अस्ति, येषु 76-77 सांसदाः, 33-74 विधानसभायाः सदस्याः च सन्ति। केन्द्रीय मन्त्रिमण्डलेन उक्तं यत् पंच प्रविधि परम्परा 5G स्पेक्ट्रम इत्यस्य सघोष विक्रयः आगामिनः मासस्य 26वें दिनांके भविष्यति। दूरसंचार विभागेन अस्मिन् विषये आवेदनानि आमन्त्रितानि। उत्तीर्णेभ्यः वचनदातृभ्यः 17.2% कुसीद दरेण 20 समान वार्षिक खण्ड प्रदेय राशि प्रदानस्य अनुमतिः भविष्यति। अस्य सघोष विक्रयस्य माध्यमेन अधिगतं स्पेक्ट्रम इत्याख्यं 10 वर्षाणाम् अवधौ समर्पयितुं शक्यते। अनेन सघोष विक्रयेण प्राप्ताय स्पेक्ट्रम इत्यस्मै कोऽपि स्पेक्ट्रम इत्यस्य उपयोग शुल्कं न भविष्यति।
भारतं श्वः आरभ्य आसियान देशानां विदेशमन्त्रिणां प्रवर्तमानस्य विशिष्टोपवेशनस्य आतिथ्यं विधास्यति। अवधेयं यत् भारतं प्रथमं वारं एतादृशस्य उपवेशनस्य आतिथ्यं कुर्वत् अस्ति। अनेन सहैव दिल्ली डायलॉग इत्यस्य द्वादशतमं संस्करणम् अपि आयोजयिष्यते। दिल्ली डायलॉग इत्यस्य वर्षस्य विषयः अस्ति हिन्द प्रशांत क्षेत्रस्य परस्परं योजनम्। मन्त्रिस्तरीय सत्रे विदेश मन्त्री डॉ एस जयशंकरः आसियान देशानां दक्षेष राष्ट्राणां विदेश मन्त्रिणः च भागं ग्रहीष्यन्ति। विदेश मन्त्रालयस्य प्रवक्ता अरिन्दम बागची आसियानं भारतस्य एक्ट ईस्ट नीतेः केन्द्रं प्रतिपादितवान्। सः प्रोक्तवान् यत् आसियान भारतयोः विदेश मन्त्रिणाम् उपवेशनं वार्ता सम्बन्धानां त्रिंशत्तमः अथ च आसियान समूहेन च सह कूटनीतिक सहाय्यस्य दशम वर्षग्रन्थिः अस्ति। श्री बागची प्रोक्तवान् यत् विंशतितः द्वाविंशतितमं वर्षं यावत् आसियान भारतयोः मित्रतायाः वर्षत्वेन उद्घोषितं जातम्। जलशक्ति मन्त्रालयः श्वः नवदिल्ल्यां जलावरण सुरक्षा अधिनियम एकविंशत्युत्तर द्विसहस्रे एकां राष्ट्रिय कार्यशालाम् आयोजयिष्यति। अस्याः कार्यशालायाः उद्देश्यम् अधिनियमानां प्रावधानैः सम्बद्धानां जनानाम् अवगमनम् जलावरण सुरक्षा प्रशासने विचारः विमर्शश्च अस्ति। देशे अधुना प्रायः चतुस्त्रिंशत् अधिक त्रिशतोत्तर पञ्चसहस्र बृहन्ति जलावरणानि एकादशाधिक चतुश्शतं च जलावरणानि निर्माणाधीनानि सन्ति। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर च दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। स्पेन देशस्य विदेश मन्त्री जोस मैनुअल अल्बोरस बुएनो अद्य नवदिल्लीं सम्प्राप्तः। असौ विदेशमन्त्रिणा सुब्रह्मण्यम् जयशंकरेण सह द्विपक्षीयेष् क्षेत्रीयेष् पारस्परिक हित सम्बद्धेष् च भूरि विषयेष् मन्त्रणाम् अकरोत्। विदेशमन्त्रालयेन उक्तं यत् भारत स्पेनयोर्मध्ये मैत्रीपूर्ण घनिष्ठश्च सम्बन्धः अस्ति। प्रवर्तन निदेशालयः धनशोधनेन सम्बद्धे नेशनल हेरल्ड विषये कांग्रेस दलस्य नेतारं राहुल गांधीनं अद्य निरन्तरं तृतीयं दिवसं परिपृच्छति। निदेशालयः यः दशहोरा पर्यन्तं परिपृच्छाम् अकरोत् धनशोधन निवारण अधिनियमस्य अनुसारेण केषुचित् सत्रेष् गांधीनः टीका पंजीकृता। भारतीय सेना अद्य प्रोक्तवान् यत् नवति दिनानन्तरं प्रथम प्रवेश प्रक्रिया अग्निवीराणां कृते भविष्यति। केन्द्र राज्य प्रशासनयोः मध्ये सहभागिता सुदृढीकरण दिशि अद्यारभ्य हिमाचल प्रदेशस्य धर्मशालायां मुख्य सचिवानां त्रिदिवसीय राष्ट्रिय सम्मेलनस्य आयोजनं भवति। राष्ट्रव्यापि कोविड रोधी सूच्यौषधीकरण अभियानान्तर्गतं देशे अद्य यावत् 50,00,095,100 कोटितोपि अधिकाः जनाः सूच्यौषधं प्राप्तवन्तः। इदानीम् अन्ते पुनरेकवारं मुख्याः वार्ताः। राष्ट्रपतिना रामनाथ कोविन्देन अद्य गोवायाः डोना पौला क्षेत्रे नूतन राजभवनस्य आधारशिला स्थापिता। निर्वाचन आयोगेन देशस्य षोडशाय राष्ट्रपति निर्वाचनाय अधिसूचना प्रवर्तिता। पंच प्रविधि परम्परा 5G स्पेक्ट्रम इत्यस्य सघोष विक्रय 26वें दिनांके जुलाई मासस्य भविष्यति। भारतं श्वः आसियान देशानां विदेश मन्त्रिणां प्रवर्तमानस्य विशिष्टोपवेशनस्य आतिथ्यं विधास्यति। इति वार्ताः।